भवति वा? आम्, करोतु प्रार्थनां कृपया। ॐ सहनाववतु सहनो भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्ति शान्ति शान्तिः। हरिः ॐ श्रीगुरुभ्यो नमः। हरिः हरिः ॐ। ओम्। नमः सर्वेभ्यः पुनरेकवारं। सर्वे कुशलिनः इति मन्ये। मम ध्वनिः श्रूयते वा? इदानीं श्रूयते महोदय। धन्यवादः। किमभवत्? सर्वं कुशलं खलु? आमां अस्तु। सिस्टम् सेट्टिङ्ग् किमपि परिवर्तनम् अभवत्। ओहो, अस्तु। यूबी महोदयस्य चित्रग्राहीमपि किमपि अभवत् इति मन्ये। इत्युक्ते तत्रापि क्लेशः वर्तते। तथा वा? यूबी महोदयस्य चित्रग्राही। ओहो, न दृश्यते वा? एकनिमिषम्। किन्तु चिन्ता मास्तु। अस्तु अस्तु, सरेम अग्रे तर्हि। हा, तर्हि अस्माकं विषयः कारकं। सर्वे स्मरन्ति इति मन्ये। सम्पूर्णं स्क्रीन् न दृश्यते महोदय। ज़ूम् सेट्टिङ्ग् किमपि PDF सेट्टिङ्ग् वा अथवा ज़ूम् सेट्टिङ्ग्? इदानीं न सम्पूर्णं स्क्रीन् न 100% फिट् न। ओहो, तर्हि किं कर्तव्यं? व्यू व्यू कण्टिन्यूस् स्क्रोल् इति खलु? कण्टिन्यू स्क्रोल् भवति किन्तु फिट् विसिबल् भवति। ज़ूम् इन् ज़ूम् मध्ये अस्ति वा किञ्चित्? न वेबएक्स् सेट्टिङ्ग् अस्ति? पीडीएफ् व्यूवर् प्रायः एक्चुअल् सैज् ज़ूम् इन् न वा? ज़ूम् टु फिट् इति अस्ति। ज़ूम् टु इति अभवत् पूर्वम्, इदानीं न दृश्यते मया। भवती एव फुल् स्क्रीन् करोतु। On your screen you can. अहमपि करोमि एव भगिनि। अस्तु, इदानीं किमपि भवति। अस्तु, दृश्यते, सम्यक् दृश्यते एव। दृश्यते वा? अस्तु अस्तु। तर्हि पञ्चमी विभक्तिः अपादानकारकम् इत्यस्य अस्माकं विषयः आसीत् इति मम स्मरणं। सत्यं वा? पञ्चमी विभक्तिः, तत्रापि कारकविभक्तिः उपपदविभक्तिः इति विषयद्वयं खलु? तत्र प्रायः कारकपञ्चमी विभक्तेः अध्ययनं जातम् इति मम स्मरणमस्ति। आं महोदय। स्मरन्ति वा सर्वे? मम स्मरणमपि अस्ति। तथा एव। अन्ये किं चिन्तयन्ति? तर्हि एकवारं वदामि, नो चेत् कश्चन पठतु एकवारं शीघ्रतया। महोदय आरम्भं करोतु, भवती एव महोदय। कारकपञ्चमी। कारकपञ्चमी, उपपदपञ्चमी, कर्मप्रवचनीयपञ्चमी चेति पञ्चमी त्रिविधा। यत् अपादानं भवति तस्मात् अपादानात् पञ्चमी भवति। अपादाने पञ्चमीविधायकं सूत्रम् एकमेव अपादाने पञ्चमी इति। अपादानसंज्ञाविधायकसूत्राणि बहूनि सन्ति। उपपदपञ्चमीविधायकानि सूत्राण्यपि सन्ति अनेकानि। कर्मप्रवचनीयसंज्ञां पुरस्कृत्य पञ्चमीविधायके द्वे सूत्रे स्तः। कारकपञ्चमी वृक्षात् पर्णं पतति। ध्रुवमपादानं ध्रुवमपाये विश्लेषे साध्ये अवधिभूतं कारकम् अपादानं स्यात्। विभागाश्रयो अपादानमिते फलितार्थः। वृक्षात् पर्णं पतति। अत्र पतधातोरर्थः अधोदेशसंयोगरूपं फलम्।
तदनुकूलक्रिया च पतनक्रियाश्रयः पर्णं कर्तृ विभागाश्रयः वृक्षः अतो वृक्षोपादानम् अपादानभूतात् वृक्षात् पञ्चमी अपादाने पञ्चमी इति सूत्रेण सप्तमं पृष्ठं पश्यन्तु। स्पष्टं खलु एतावत्पर्यन्तं? द्वितीयः नियमः पापात् जुगुप्सते अधर्मात् विरमति धर्मात् प्रमाद्यति एकनिमिषं महोदय, तस्मात् पूर्वं तर्हि अत्रापि यथा सर्वेषां कारकाणां यथा तत्र प्रक्रिया भवति अत्रापि अपादानम् इति कारकं खलु। तर्हि अपादानकारकविधायकं सूत्रम् एतद् ध्रुवमपाये अपादानम् प्रथमं सूत्रं कारकविधायकसूत्रम् अपादानसंज्ञाविधायकसूत्रं वदतु अथवा कारकविधायकसूत्रं वदतु खलु। अपादाने पञ्चमी इति एकमेव सूत्रम्। बहूनि सूत्राणि सन्ति, तैः अपादानसंज्ञा विधीयते। यत्र कुत्रापि अपादानसंज्ञा विधीयते तत्र अपादाने पञ्चमी इति एकेन सूत्रेण एव तस्य पदस्य पञ्चमी विभक्तिः इति वयं स्मरामः इति मन्ये। तर्हि अत्र कैः सूत्रैः अपादानसंज्ञा भवति इति प्रश्ने सति अत्र प्रथमं सूत्रमस्ति ध्रुवमपाये अपादानम्। तर्हि अत्र अपाये इत्युक्ते विश्लेषे इत्युक्ते कुत्रचित् विभागः भवति। तस्यां दशायां तस्मिन् अवसरे विभागाश्रयः यः तद्ध्रुवं तस्य अपादानसंज्ञा भवति इति वयं दृष्टवन्तः। तत्र च सामान्य उदाहरणं किं? वृक्षात् पर्णं पतति। अत्र वृक्षः ध्रुवम् अवधिभूतं, तस्मात् तस्य विभागाश्रयस्य वृक्षस्य अपादानसंज्ञा। स्मरन्ति वा सर्वे? हा, तर्हि अग्रे जेके महोदय पठितुं शक्यते वा? पापात् जुगुप्सते। पापात् जुगुप्सते अधर्मात् विरमति धर्मात् प्रमाद्यति। जुगुप्सा विराम उपसंख्यानं तत्र विभागः करणीयः। उपसंख्यानम् इति एकं पदं। तस्मात् पूर्वं केषाम् उपसंख्यानम्? उपसंख्यानम् इत्युक्ते परिगणना, तस्यापि गणना भवतु अत्र इति अर्थः। उपसंख्यानं कस्य उपसंख्यानं? केषाम् उपसंख्यानम् इत्युक्ते षष्ठ्यन्तं पदं, बहुवचनान्तं षष्ठ्यन्तं पदं पूर्वं किमस्ति? जुगुप्सा विराम प्रमादार्थानां। तर्हि पठतु पुनरेकवारं। जुगुप्सा विराम प्रमादार्थानाम् उपसंख्याना वा जुगुप्सा विराम प्रमादार्थक धातुभिः योगो जुगुप्सा विषयस्य विराम विषयस्य प्रमाद विषयस्य च अपादानसंज्ञा भवति। पापात् जुगुप्सते अत्र जुगुप्स्यायाः विषयः पापं, तस्य अपादानसंज्ञा प्रकृतवार्तिकेन अपादानभूतात् पापात् पञ्चमी अपादाने पञ्चमी इति सूत्रेण। पापात् जुगुप्सते पापविषये न रमते। अधर्मात् विरमति अत्र विरामस्य विषयो धर्मः, तस्य अपादानसंज्ञा भवति। अपादानभूतात् अधर्मात् पञ्चमी अपादाने पञ्चमी इति सूत्रेण। अधर्मात् विरमति अधर्म विषये न प्रवर्तते इत्यर्थः। धर्मात् प्रमाद्यति अत्र प्रमादस्य विषयः धर्मः, तस्य अपादानसंज्ञा। अपादानभूतात् धर्म्यात् पञ्चमी अपादाने पञ्चमी इति सूत्रेण। धर्म्यात् प्रमाद्यति धर्म विषये मुह्यति इत्यर्थः।
धर्म न तु धर्म्य, धर्म धर्म सर्वत्र धर्म इत्येवम्। अस्तु, तर्हि अत्र प्रथमे परिच्छेदे किम् अभवत्? कस्य अपादानसंज्ञा? अत्र वृक्षात् पर्णं पतति, यत्र वृक्षः विभागाश्रयः तस्य अपादानसंज्ञा इति मुख्यसूत्रम्। तत्र एतद्वार्तिकं वदति, अत्र न केवलं विभागाश्रयस्य अपादानसंज्ञा, तत्र अन्यानि अपि पदानि सन्ति। कानि तानि इत्युक्ते जुगुप्सा, विराम, प्रमाद, एतदर्थकधातुभिः योगे, एतदर्थकधातुभिः योगे अपादानसंज्ञा भवति। यत्र जुगुप्सा विराम प्रमादार्थकधातूनां प्रयोगः भवति, तत्र यत् पदमस्ति तस्य अपादानसंज्ञा। उदाहरणार्थम् अत्र जुगुप्सते, जुगुप्सा इत्युक्ते डिस्गस्ट् इति वयं दृष्टवन्तः खलु। अत्र जुगुप्सायाः विषयः पापम्। किं जुगुप्सते? कस्य जुगुप्सा अत्र इत्युक्ते पापस्य। तर्हि जुगुप्सायाः विषयः पापम्। तर्हि पापस्य अपादानसंज्ञा केन सूत्रेण? प्रकृतवार्तिकेन। प्रकृत इत्युक्ते इदानीं वयं यत् पठन्तः स्मः तेन वार्तिकेन। तथैव विरामार्थकधातुः, अत्र विरमति इति प्रयोगः क्रियापदम्। विरमति, तस्य विरामस्य विषयः अधर्मः। तर्हि अधर्मस्य अपादानसंज्ञा। अर्थः तु किमिति स्पष्टः भवति खलु। अत्र पापात् जुगुप्सते इत्युक्ते पापविषये न रमते। अधर्माद् विरमति इत्युक्ते अधर्मविषये न प्रवर्तते, विरामः प्राप्नोति। तत्र अन्तिमम् उदाहरणमस्ति धर्मात् प्रमाद्यति, धर्मविषये मुह्यति, नेग्लिजेन्स् नास्ति धर्मविषये इत्यर्थः। स्पष्टम् एतावत्पर्यन्तम्? महोदय, तर्हि यदि धार्मिकानां पापात् जुगुप्सते इति वदामः, पापिष्ठानां पापात् प्रमाद्यति इति वक्तुं शक्नुमः वा? आमामां, तथैव सामान्यार्थः तथैव। उत्तमम्। पापात् प्रमाद्यति इति पापिष्ठानां। पापात् प्रमाद्यति इत्युक्ते पापविषये मुह्यति। आम्, मुह्यति इत्युक्ते नेग्लिजेन्स् अस्ति, प्रमादः अस्ति तस्य विषये। उत्तमम्। अग्रे गुरुमहोदय अस्ति वा? पठतु कृपया तर्हि। चोरात् बिभेति। चोरात् बिभेति, व्याघ्रात् रक्षति, भित्रार्थानां भयहेतुः, भयार्थानां त्राणार्थानां च प्रयोगे भयहेतुः अपादानं स्यात्। चोरात् बिभेति, अत्र भयहेतुः चोरः, अतः चोरः अपादानम्। चोरात् पंचमी। व्याघ्रात् रक्षति, अत्र भयहेतुः व्याघ्रः, अतः व्याघ्रः अपादानम्। व्याघ्रात् पंचमी। चोरात् बिभेति, चोरेण हेतुना भीतिम् आप्नोति इत्यर्थः। व्याघ्रात् त्रायते, व्याघ्रेण हेतुना तत्कृतवधनिवृत्त्यै आत्मानं रक्षति इत्यर्थः। तर्हि अत्र भीत्रार्थानां भयहेतुः। तर्हि अत्र भयार्थानां त्राणार्थानां च प्रयोगे भयहेतुः यः अस्ति तस्य अपादानम्। साक्षात् अत्र सर्वत्र भी धातोः एव प्रयोगः अस्ति, तदा एव अपादानसंज्ञा भवति इति न। भयार्थानां त्राणार्थानां च प्रयोगे अत्र त्रीणि उदाहरणानि दृश्यन्ते। चोरात् बिभेति, अत्र भयहेतुः कः? हेतु इत्युक्ते कारणं। भयस्य कारणम् अत्र कः? चोरः। तस्मात् चोरः अपादानम्। चोरात् पञ्चमी इति तु भवति एव, तस्य पदस्य पञ्चमी भवति एव। अग्रिमे उदाहरणे व्याघ्रात् रक्षति, अत्र त्रार्थकः धातुः रक्षणं। त्रा इत्युक्ते त्रायते, रक्षणं करोति खलु। तर्हि अत्र साक्षात् त्रायते इत्येव नास्ति, रक्षति अस्ति। तर्हि किं? समानार्थकक्रियापदम् अस्ति। तर्हि
अत्रापि अस्य सूत्रस्य प्रसक्तिः अत्र रक्षणक्रिया भवति। तर्हि अत्र रक्षणक्रिया कदा भवति? कस्यचित् भयः अस्ति एव खलु। कस्यचित् तत्र किं वदामः, केनचित् किञ्चित् हानिः भवितुमर्हति। केनचित् कारणेन काचित् हानिः भवितुमर्हति। तत्र एव रक्षणस्य उपयोगः खलु। तर्हि अत्र रक्षति, अस्मिन् वाक्ये रक्षणं भवति। तर्हि अस्मिन् वाक्ये कः भयः, कस्मात् भयहेतुः कः, भयस्य कारणं किम् इति प्रश्नः पृच्छामः। तर्हि उत्तरं किं प्राप्नुमः? भयहेतुः व्याघ्रः। तर्हि अत्र वाक्यस्य अर्थं ज्ञात्वा वयं निर्णेतुं शक्नुमः अस्मिन् वाक्ये रक्षणक्रिया, अस्मिन् वाक्ये भयहेतुः व्याघ्रः, अतः व्याघ्रः अपादानम्। स्पष्टं? सूत्रे किम् उक्तमस्ति? भयहेतुः यः सः अपादानम्। अत्र भयहेतुः व्याघ्रः, अतः व्याघ्रः अपादानम्। एकवारं व्याघ्रः अपादानम् इति निश्चितं भवति चेत् अपादाने पञ्चमी इति सूत्रेण तस्य पदस्य पञ्चमी व्याघ्रात् इति रूपम् उत्पद्यते। तथैव व्याघ्रात् त्रायते, समानार्थकः एव प्रयोगः। स्पष्टं? कस्य कदा पञ्चमी इति स्पष्टतया जानीमः? स्पष्टं खलु? अग्रे स्मिता महोदया पठितुं शक्यते वा? शिष्यः आं महोदय। पठतु कृपया। शिष्यः उपाध्यायात् अधीते आख्यातोपयोगे नियमपूर्वक विद्यास्वीकारे वक्ता अपादानं स्यात्। वक्ता अध्यापयिता। शिष्यः उपाध्यायात् अधीते नियमपूर्वकविद्यायाः स्वीकर्ता शिष्यः, अतः शिष्यः कर्ता। तस्य अध्यापयिता उपाध्यायः, अतः उपाध्यायः अपादानम्। उपाध्यायात् पञ्चमी। शिष्यः उपाध्यायादधीते नियमविशेषपूर्वकम् उपाध्यायस्योच्चारणम् अनुच्चारति इत्यर्थः। अनुच्चारयति इत्यर्थः। तर्हि अत्र सूत्रे आख्याता उपयोगे, तर्हि अत्र उपयोगे इत्यस्य कश्चन विशेष अर्थः। कः अर्थः इत्युक्ते नियमपूर्वकविद्यास्वीकारः इति तस्य अर्थः। नियमपूर्वकविद्यास्वीकारः इत्युक्ते किम्? नियमविशेषपूर्वकम् उपाध्यायस्य उच्चारणं, तम् उच्चारणं श्रुत्वा शिष्यस्य अनुच्चारणम्, एतादृशी प्रक्रिया यत्र भवति तस्य नाम नियमपूर्वकविद्यास्वीकारः, उपयोगः। एतादृशी क्रिया यत्र भवति तत्र यः आख्याता, अध्यापयिता, वक्ता सः उपादानम्। उपादानम् एकवारं भवति चेत् उपादाने पञ्चमी, उपाध्यायात् इति पदम् उत्पद्यते। स्पष्टम्? तर्हि अग्रे उपसर्गः एव भिन्नः किल। उपादानम् अपादानम्। कुत्र? उपयोगे इत्यत्र वा? उपादानम् इति उक्तवान् किल। कुत्र उपादानम् अस्ति भवति? भवान् उक्तवान् अपादानम् इति। अत्रापि अपादानमेव, उपादानम् इति नास्ति। नास्ति नास्ति, अहम् उपादानम् इति उक्तवान् वा? क्षम्यताम्, अपादानमेव संज्ञा सर्वत्र। अपादानमेव संज्ञा, कारकसंज्ञा। उपयोगः इति प्रयोगः, तस्य पदस्य प्रयोगः अत्र अपादानमेव। क्षम्यताम्। अस्तु, अग्रे शैलजा महोदया पठितुं शक्यते वा? तन्तुभ्यः पठतु कृपया। तन्तुभ्यः पटो भवति। जनिकर्तुः प्रकृतिः। जायमानस्य हेतुः अपादानं स्यात्। तन्तुभ्यः पटो भवति। अत्र जायमानः पटः, तस्य हेतुः तन्तवः, अतः तन्तवः अपादानम्। ततो पञ्चमी। तन्तुभ्यः पटो भवति। तन्तुभ्यः पटो जायते इत्यर्थः।
तर्हि अत्र किं जनिकर्तुः इत्युक्ते जायमानः यः सः। अत्र तन्तवः सन्ति, पटः भवति, पटस्य निर्माणं भवति इति प्रसङ्गः अस्ति अत्र। अत्र पटः भवति, पटस्य उपादानकारणम् अत्र वक्तुं शक्नुमः। इत्युक्ते तस्य मटेरियल् किमस्ति? तन्तवः। अस्यां दशायां प्रकृतिः इत्युक्ते कारणं, हेतुः, कारणं। तर्हि जनिकर्तुः प्रकृतिः। अस्मिन् उदाहरणे यदि जनिकर्ता पटः, तर्हि पटस्य प्रकृतिः इत्युक्ते पटस्य कारणं किमस्ति? अत्र तन्तवः। तस्मात् तन्तवः हेतुः, तन्तवः अपादानं, ततः पञ्चमी तन्तुभ्यः इति रूपं सिद्ध्यति। एतादृशं प्रयोगं तु वयं बहुत्र पश्यामः खलु। किञ्चित् किं वदामः, उदाहरणं चिन्तयितुं शक्नुमः। किमपि किञ्चित् अस्ति, तत्र किमपि उत्पद्यते चेत् विश्वं भवति। कथं भवति? ब्रह्मा अस्ति इति चिन्तयतु। ब्रह्म अस्ति, ब्रह्मणः विश्वं भवति, जायते इति वक्तुं शक्नुमः। विश्वः जायते। अस्तु, अग्रे सरेम। एतावत्पर्यन्तं यत् पठितं तत्र सर्वं स्पष्टम्। एतानि सूत्राणि, अत्र सूत्रचतुष्टयम् एकं वार्तिकम् इति पञ्च वाक्यानि वक्तुं शक्नुमः। तैः किं भवति? अपादानसंज्ञा भवति। ध्रुवमपाये अपादानं प्रथमं सामान्यसूत्रं, जुगुप्साविरामप्रमादार्थानाम् उपसंख्यानं वार्तिकं, भीत्रार्थानां भयहेतुः तृतीयं सूत्रम्, अख्यातोपयोगे इति चतुर्थं सूत्रं, जनिकर्तुः प्रकृतिः इति पञ्चमं सूत्रम्। एतैः किम्? अपादानसंज्ञा। महोदय, अत्र द्वितीयसूत्रस्य संख्या नास्ति, किमर्थम्? वार्तिकमस्ति महोदय, तत् सूत्रं नास्ति साक्षात्। वा इत्यनेन एतत् सूत्रं नास्ति, वार्तिकमस्ति। महर्षि पाणिनिना रचितानि एतानि सूत्राणि। तर्हि तत्र वार्तिकाकारः अन्यः, सः तत्र वार्तिकानि पूरयन्ति। अस्तु, अग्रे सरेम। तर्हि अग्रे युबि महोदय पठितुं शक्यते वा? उपपदपञ्चमी। आं महोदय, इदानीं मम कम्प्यूटर् प्राब्लम् अस्ति, तेन कारणेन ऐफोन् मध्ये अहं पठामि। पठतु। साक्षात् पुस्तकमस्ति चेत् तत् दृष्ट्वा अपि पठितुं शक्यते। अस्तु। उपपद पंचमी। प्राध्यापकात् प्राध्यापकात् प्राचार्यः अन्यः, न्यायाधीशात् न्यायवादी भिन्नः, अर्जुनात् कार्तवीर्यार्जुनः इतरः, सर्वेभ्यः विलक्षण एव, ननु सप्तभ्यः पदार्थेभ्यः तमः अर्थान्तरम्, ग्रामात् आराद् वनम् अस्ति, संस्कृतात् ऋते संस्कृतिः दुर्गेया, ग्रामात् उत्तरो विद्यालयः, वैशाखात् पूर्व चैत्रः। अत्र बहूनि उदाहरणानि दत्तानि। तर्हि भवान् दूरवाणीं दृष्ट्वा एव पठति वा पुस्तकं दृष्ट्वा? पुस्तके दृष्ट्वा पठामि। अस्तु। किञ्चित् भेदः अस्ति वा? न कुत्रचित् भवता यत् पठितं तत्र अत्र किञ्चित् भेदः, न तु विशेषभेदः। यथा प्राध्यापकात् अत्र न्यायाधीशात् इति किमपि श्रुतं मया,
तत्र न्यायाधीशात् इति अस्ति। आम् मम दोषः महोदय। अस्तु अस्तु, तथैव वीक्षणः इति दत्तमस्ति अत्र पुस्तके, तत्र मुद्रणदोषः वा विलक्षणः एव अपेक्षितः, वीक्षणः एव दत्तमस्ति। आम् आम्, पुस्तके अपि सर्वेभ्यो वीक्षणः एषः खलु, चतुर्थं पुस्तके वाक्यम् विलक्षणः दत्तमस्ति। अस्ति वा? आम्, प्रायः विलक्षणः एव भवेत्। अत्र मम पुरतः सङ्गणके यत् अस्ति तत्र वीक्षणः इति लिखितमस्ति, प्रायः मुद्रणदोषः, अत्र विलक्षणः एव समीचीनं भासते। अस्तु, अग्रे पठतु महोदय। अन्यारादीतरर्थे दिक्शब्दाञ्चुत्तरपदाजाहि युक्ते युवि महोदय, सः गतवान् प्रायः, नास्ति अत्र। इदम् इदानीम् अहं जानामि रामायणं कथं पठनीयम् इति। यदा बृहत् वाक्यमस्ति, बृहत् पदमस्ति, भवान् अत्र यथा पठितवान् तथा एव पठनीयम्। न न न, तथा इति न वक्तुं शक्नुमः। प्रायः रामायणस्य पद्धतेः प्रक्रिया भिन्ना भवेत्। अत्र तु तर्हि युवि महोदयः प्रायः आगच्छेत्, तस्य कृते प्रायः सम्पर्कस्य त्रुटनं जातम् इति दृश्यते। तर्हि सरेम अग्रे। विद्या महोदय, पठितुं शक्यते वा? आं महोदय। पठ। अन्यारादितरर्थे दिक् शब्दाञ्चुत्तरपदाजाहि युक्ते। अन्य आरात् इतर ऋते दिक् शब्द अञ्चुत्तरपद आच् आहि इत्येतैर्योगे पञ्चमी विभक्तिः भवति। अत्र अर्थग्रहणं कर्तव्यं। तेन तत्पर्यायान् अपि प्रयोगे पञ्चमी भवति। सूत्रे तदा इतरग्रहणं स्पष्टार्थम् इति ज्ञेयम्। तर्हि अत्र एकवारं पश्यतु। अत्र सूत्रे कानि कानि पदानि सन्ति? अन्यारादीतरर्थे दिक्शब्दाञ्चुत्तरपदाजाहि युक्ते इत्यत्र पृथक्तया पठामः चेत् अन्य आरात्, दृश्यते वा अत्र साक्षात् अन्य एतावत्पर्यन्तम्, आरात् तत्र तकारस्य दकारः सन्धिं भूत्वा, क्षम्यताम्, अन्य आरात् इतर, तदनन्तरं ऋते, ऋते इत्यस्य साक्षात् अर्थे इति जातम् अत्र सन्धिं भूत्वा। यथा महर्षिः भवति खलु, ऋकारस्य अर् भवति, तदेव जातम् अत्र। अन्य आरात् इतर ऋते, तस्मात् परं किं? दिक्शब्द अञ्चुत्तरपद एतावत्पर्यन्तम्। मया किमपि प्रतिध्वनिः श्रूयते। अञ्चुत्तरपद आच्, तदनन्तरं चकारस्य जकारः सन्धिं भूत्वा, तदनन्तरम् आहि युक्ते। स्पष्टम्? एतेषां पदानाम् अत्र कथं क्रमः, कः क्रमः भवति इति स्पष्टं खलु? अन्य आरात् इतर ऋते दिक्शब्द अञ्चुत्तरपद आच् आहि इत्येतैः योगे पञ्चमी विभक्तिः भवति इति दत्तम्। अत्र अन्य इत्यर्थ ग्रहणं कर्तव्यम् इत्युक्ते अन्य इति प्रथमं पदं यदस्ति तेन न केवलम् अन्यपदस्य तदर्थक अन्यानि अपि यानि पदानि सन्ति तेषामपि ग्रहणं कर्तव्यम्, उपसङ्ख्यानं परिगणना कर्तव्या इति अर्थः। तर्हि अत्र अन्यर्थकः अन्यत् अपि पदमस्ति अत्र अस्मिन् समूहे। किं तत् पदम्? अन्यर्थकः अन्यत् पदं किमस्ति अस्मिन् समूहे? भिन्नः। अस्मिन् समूहे नास्ति खलु। अन्य आरात् इत्युक्ते समीपे दूरे वा। आरात् इत्यस्य अर्थः अस्ति समीपे दूरे।
इतर उत्तमम् इतर इत्यस्य अर्थः अन्यः तावदेव ऋते विना वयं जानीमः दिक् शब्दः दिक् इत्युक्ते डायरेक्शन् दिक् शब्द अञ्चूत्तरपद इति कश्चन किञ्चित् वक्तव्यं तत्र आच् आहि इति एते प्रत्ययौ एतौ प्रत्ययौ एते प्रत्ययौ तस्यापि किञ्चित् तस्य विषये अपि किञ्चित् वक्तव्यं तर्हि अन्यर्थकः पदमस्ति इतर तर्हि अत्र प्रश्नः उदेति यदि अन्य इत्यनेन अन्यर्थकपदानामपि ग्रहणं भवतु इति उक्तं चेत् किमर्थम् अत्र इतर अपि स्थापितव्यम् अत्र वैयाकरणः बहु प्रश्नाः वदन्ति खलु तर्हि अत्र सः प्रश्नः यदि भवति चेत् इतरग्रहणं स्पष्टार्थम् इत्येव दत्तमस्ति अत्र स्पष्टता भवतु अन्यः इत्यनेन न केवलम् अन्यपदम् अन्य अर्थकाः अन्यानि अपि पदानि अन्यर्थकानि अन्यानि अपि पदानि अत्र गृहीतव्यानि इति सूचयति एतत् सूत्रम् इतर इति पदं केवलं स्पष्टार्थम् इति ज्ञेयम् इति उक्तमस्ति अत्र स्पष्टं विद्यामहोदय अग्रे तदेव दलकृत्यम् इति करोति वा महोदय किमर्थम् इतर इति तदेव दलकृत्यम् दलकृत्यम् इत्यस्य प्रक्रिया प्रायः अन्यैः न श्रुता तस्मात् कारणात् तस्य इदानीमेव चर्चा मास्तु किन्तु अत्र केवलं स्पष्टार्थम् इति उक्तम् अस्तु विद्यामहोदय पठतु अग्रे उदाहरणानि पठतु प्राध्यापकात् अर्थान्तरम् इति पञ्चसु वाक्येषु अन्यार्थकशब्दयोगात् पञ्चमी श्रूयते किं भवति अत्र प्राध्यापकात् इत्यत्र आरभ्य अर्थान्तरम् एतावत् पर्यन्तं कति वाक्यानि प्रथमं वाक्यं वदतु कति पञ्चवाक्यानि पञ्चवाक्यानि सर्वैः गण्यते वा प्राध्यापकात् प्राचार्यः अन्यः प्रथमं न्यायाधीशात् न्यायवादी भिन्नः द्वितीयम् अर्जुनात् कार्तवीर्यार्जुनः इतरः तृतीयं सर्वेभ्यो विलक्षणः एषः चतुर्थं ननु सप्तभ्यः पदार्थेभ्यः तमः अर्थान्तरमिति पञ्चमं वाक्यं तर्हि एतानि पञ्चवाक्यानि अत्र किमुक्तमस्ति प्राध्यापकात् आरभ्य अर्थान्तरं पर्यन्तं यानि पञ्चवाक्यानि सन्ति तेषां विषये इति पञ्चसु वाक्येषु अन्यार्थकशब्दयोगात् पञ्चमी श्रूयते तर्हि एतेषां पञ्चवाक्यानां विषये एकत्र एव अत्र किञ्चित् उक्तमस्ति किमुक्तमस्ति अन्यार्थकशब्दयोगात् पञ्चमी श्रूयते तर्हि वदतु विद्यामहोदय अत्र कुत्र कुत्र पञ्चमी कस्मात् कारणात् ग्रामात् आरात् वनम् न अत्र एतेषां पञ्चवाक्यानां विषये एव प्रथमे वाक्ये किं जातं प्राध्यापकात् प्राचार्यः अन्यः कः अर्थः प्राध्यापकः भिन्न प्राचार्यः प्राध्यापकात् भिन्नः अन्यः अस्ति भिन्नः अस्ति अन्यः अस्ति तत्र भेदः जायते भेदः अस्ति तयोः मध्ये उत्तमं तयोर्मध्ये भेदः अस्ति इति अर्थः द्वितीयवाक्ये न्यायाधीशात् न्यायवादी भिन्नः कः अर्थः न्यायवादी भिन्नः अस्ति न्यायाधीशः भिन्नः अस्ति कः अर्थः तत्र न्यायवादी इति कोऽपि न्यायम् अनुसरति वदति सः न्यायवादी अस्ति वा लॉयर जस्टिस लॉयर जड्ज आम् न्यायस्य पक्षे वादं करोति न्यायवादी न्यायाधीशः न्यायस्य अधीयते सः तर्हि जड्ज् लायर् अनयोः मध्ये भेदः भिन्नः अर्जुनात् कार्तवीर्यार्जुनः इतरः कार्तवीर्यार्जुनः
कार्तवीर्यार्जुनः इति कश्चन भिन्नः। तस्य सहस्राणि हस्ताः सन्ति। अहं न स्मरामि तस्य विषये का कथा इति। जानाति वा कोऽपि? आम्, यदा कदापि मम किमपि वस्तु न द्रष्टुं शक्नोमि चेत् अहं कार्तवीर्यार्जुनं प्रार्थयामि, सः झटिति अन्वेष्य मह्यं ददाति। उत्तमं। तर्हि तस्य का अस्ति कथा, कुत्र आगच्छति तत्? सः परशुरामस्य विषये अपि अस्ति किल, तत्र युद्धं भवति, कार्तवीर्यार्जुनः पराजयं प्राप्नोति। तावती काचित् कथा अस्ति खलु। कथा इत्युक्ते अस्माकं शास्त्रे उक्तमस्ति, न कथा इति न वक्तव्या तत्र। अस्तु, तर्हि अत्र वाक्यस्य कः अर्थः विद्यामहोदय? अर्जुनः भिन्नः, कार्तवीर्यार्जुनः इतरः भिन्नः। अग्रिमे वाक्ये सर्वेभ्यो विलक्षणः एषः। इत्युक्ते सर्वेभ्यो विलक्षणः एषः। अत्र गणद्वयमिति चिन्तयतु। प्रथमे गणे सर्वे जनाः, द्वितीये गणे एषः। कः एषः वयं न जानीमः, कश्चन एषः प्रद्वितीये गणे, प्रथमे गणे सर्वे। तर्हि अनयोः गणयोः भेदः अस्ति। कथम् इत्युक्ते एषः विलक्षणः, किञ्चित् वैशिष्ट्यमस्ति अस्य, एतस्य किञ्चित् वैशिष्ट्यमस्ति, अयं जनः एषः विलक्षणः। स्पष्टं? तर्हि अन्यः श्रेष्ठता एव डिस्टिंग्विश्ड् भवति किल, न तु इन्फेमस् किल महोदय। विलक्षण इत्युक्ते विशेषः एव। कथं विशेषः? सम्यक् विषये विशेषः वा न? न, तथा अत्र उक्तं नास्ति। साक्षात् वाक्ये उत्तमतया अधमतया इति किमपि उक्तं नास्ति। अग्रिमे वाक्ये, पञ्चमे अन्तिमे वाक्ये किं भवति? महोदय, तस्मात् पूर्वं यूबी महोदय सूचितवान्, अत्र वाट्साप् गणे सन्देशं प्रेषितवान्। वेबएक्स कीप्स् किकिंग मी ऑफ, I lose the audio and video. I will listen to the recording. Any suggestion as to possible cause and solution, please let me know. तर्हि यदा सः अत्र आगच्छति तर्हि एक्सेप्ट कर्तव्यं वा? मम पुरतः तादृशं किमपि। Meeting was locked before I unlocked it, but he can try again then. He can probably restart the computer once. Sometimes it helps. Maybe just post a message then in WhatsApp someone. If possible, yeah. अस्तु। ननु सप्तभ्यः पदार्थेभ्यः तमः अर्थान्तरम्। ननु सप्तभ्यः पदार्थेभ्यः तमः अर्थान्तरम्। अत्र किञ्चित् वक्तव्यमस्ति मया। एतत् प्रायः तर्कसङ्ग्रहनाम्ना किञ्चित् कश्चन ग्रन्थः अस्ति। न्यायवैशेषिक इति दर्शनशास्त्राणि सन्ति, दर्शनशास्त्रे स्तः। तत्र किं भवति, दर्शनशास्त्रे पदार्थानां निरूपणं भवति। पदार्थानाम् इत्युक्ते यत्किमपि अस्माकं पुरतः अस्ति, विश्वमस्ति, तत्र किमस्ति इत्यस्य विषये बहु विचाराः सन्ति। पृथिवी अस्ति, आपः, वायुः, आकाशः, पदार्थानि इति वक्तुं शक्नुमः। पदार्थाः तथा एव अन्ये अपि पदार्थाः सन्ति, यथा मनः इति पदार्थः अस्ति वा न वा, एतादृशः तत्र बहवः विचाराः सन्ति। तत्र कश्चन प्रश्नः अस्ति, तमः इति भिन्नः पदार्थः अस्ति वा? तमः इत्युक्ते शाडो इति चिन्तयतु। डार्क्नेस्, शाडो, स्पष्टं? तमः। तर्हि प्रश्नः तत्र अस्ति, तमः इति भिन्नः पदार्थः अस्ति वा न वा इति प्रश्नः। तर्हि तस्य समाधानं
किञ्चित् अस्ति, तमः इति भिन्नपदार्थः नास्ति, यत्र तेजः नास्ति, तेजसः अभावः तमः इति कैश्चित् उक्तमस्ति तत्र। तस्य विषये एतद् वाक्यमस्ति। सप्तपदार्थाः सप्तभ्यः पदार्थेभ्यः अर्थान्तरम् इत्युक्ते भिन्नं तमः इति। तर्हि यदि दर्शनानाम् अध्ययनं भवति चेत् इत्यस्य परिचयः भवति, नो चेत् अत्र केवलम् अर्थान्तरम् इति अन्यः इतरः एतादृशः अन्यत् पदं समानार्थकम् अन्यत् पदम् इत्येव चिन्तयन्तु। अर्थः तरः तमः इति अस्ति, तादृशं नास्ति। तादृश नास्ति, तमः तमस् डार्क्नेस् शाडो तादृशः। यदि शास्त्रं न जानाति चेत् अस्य तथा भ्रमः भवितुमर्हति। अहं तत् पुस्तकं सौम्या भगिन्याः कृते उट्टङ्कनं कृतवती, सम्पूर्णं पुस्तकं, किन्तु किमपि न अवगतवती। किं पुस्तकं तत्? तर्कसङ्ग्रहः वा? व्योमपाठशालां सपाठयति किल, उत्तमम्। कृष्णापुर, किन्तु अहं किमपि न अवगतवती। अस्तु, तर्हि भवत्याः हस्ते तु गतः सः ग्रन्थः हस्ततः। अस्तु, तर्हि तस्यापि लाभः एव भवति। अस्तु, एतत् स्पष्टम् एतावत्पर्यन्तम्। तर्हि अग्रिमं वाक्यं पठतु विद्यामहोदय। अस्तु। ग्रामात् आरात् वनम् अस्ति। ग्रामात् दूरं समीपं वा वनम् अस्ति इत्यर्थः। आरात् दूरं समीपं वा। तावदेव, सुलभः एव खलु। आरात् इत्यस्य अर्थः दूरं, क्षम्यतां, समीपं वा। समानार्थकः। कुत्रचित् आरात् इत्यस्य अर्थः दूरं, कुत्रचित् अर्थः समीपः। ग्रामात् आरात् वनमस्ति इत्येव वाक्यं द्रक्ष्यामः चेत् दूरमस्ति वा समीपमस्ति वा न जानीमः। तत्र वक्तुः इच्छा का इति वयं न जानीमः। तादृशमपि पदानि सन्ति। अग्रे महोदय, किमर्थं पञ्चेषु वाक्येषु एका गणना अभवत्, अनन्तरं ग्रामात् इति आरभ्य अन्यगणः द्वितीयगणे स्थापितमस्ति महोदय? अत्र लेखकेन तथा कृतं खलु। अन्य इतर अनयोः कृते अत्र अन्ये समानार्थकपदानि अन्यानि अपि सन्ति। तानि गृहीत्वा अत्र रचितमस्ति। तदनन्तरम् आरात्, तस्मात् परं ऋते दिक्शब्दः इति। अन्यत्र क्रमः समानमेव। So the author chose to group these two together and use 5 examples for these two. तदनन्तरम् आरात् इति आगच्छति। अग्रे पठामि वा? अन्य कोऽपि पठति वा? गुरुमहोदय। संस्कृतात् ऋते संस्कृतिः दुर्ज्ञेया। संस्कृतं विना संस्कृतिः दुर्ज्ञेया इत्यर्थः। ऋते इत्युक्ते विना इति वयं जानीमः खलु। ऋते इति पदं सर्वे जानन्ति वा न वा? भगवद्गीतायामपि अस्ति। ऋते पीतिकां न भविष्यन्ति सर्वे येव स्थिता प्रत्यनिकेषु योधाः। 11 अध्यायः अस्ति। अस्तु, तर्हि अत्र ऋते इत्युक्ते विना। संस्कृतात् ऋते संस्कृतिः दुर्ज्ञेया। दुर्ज्ञेया इत्युक्ते किम्? अवगन्तुं क्लेशः भवति इति। जानाति, ज्ञाधातु एव। सुलभं नास्ति इति। दुर् इति उपसर्गः कृद्धार्थपदं न सूचयति वा? दुर् इति दुर्जनः इति। तावदेव। ज्ञेया इत्युक्ते अवगन्तव्या। जानाति। अवगन्तव्या। ज्ञेया इत्युक्ते तथा न, अवगन्तव्या इति न। तर्हि ज्ञेया इत्युक्ते ज्ञातुं शक्नुमः।
ज्ञानाय योग्यः इत्येव। ज्ञानं ज्ञेयं हा तथा। तर्हि दुर्ज्ञेय इत्युक्ते विरुद्धार्थः। तत्र क्लेशः भवति, अवगमनार्थे क्लेशः भवति। संस्कृतेः अवगमनार्थं क्लेशः भवति इति अर्थः। संस्कृतिः दुर्ज्ञेया। कदा? दुर्ज्ञेया तृतीया विभक्ति वा नामपदरूपेण अस्ति वा अत्र? नामस्ति। ज्ञेयः सुबन्तपदम्। आकारान्त स्त्रीलिङ्ग प्रथमा विभक्ति एकवचनपदं। संस्कृतिः इत्यस्य विशेषणम्। कीदृशी संस्कृतिः? दुर्ज्ञेया संस्कृतिः। कृदन्तं किल महोदय? सत्यं। यप्रत्यय कृदन्तमेव। तर्हि कृदन्तानां सुबन्तरूपाणि भवन्ति खलु? आम्, तावत्। अर्थः स्पष्टः वा? संस्कृतिः दुर्ज्ञेया। कदा? अत्र किम् उक्तमस्ति? संस्कृतात् ऋते। संस्कृतभाषां यदि वयं न जानीमः तर्हि अस्माकं संस्कृतिमपि सुलभतया न ज्ञातुं शक्नुमः इति सर्वमत्र उक्तमस्ति। एतेन पदचतुष्टयेन सर्वम् उक्तमस्ति अत्र। स्पष्टम्? अग्रे गुरुमहोदय। ग्रामात् उत्तरः विद्यालयः, ग्रामावधिकः उत्तरदिक्वर्ती विद्यालयः इत्यर्थः। दिक्शब्दाः नाम रूढ्या, दिग्विशेषवाचकाः पूर्वादयः, कालवाचकाः पूर्वादयः च। तर्हि अत्र सूत्रे किमस्ति? दिक् शब्दः इति उक्तं खलु? तर्हि दिक् शब्देन किं सूचितम् इत्युक्ते, दिक् शब्देन रूढ्या दिक् शब्दस्य यः अर्थः अस्ति, दिग्विशेषवाचकाः पूर्वादयः, पूर्वः, उत्तरः, दक्षिणः, तेषां परिगणना। तथैव कालवाचकाः पूर्वादयः इत्यपि। कालवाचकः इत्युक्ते काचित् घटना भवति तस्मात् पूर्वम् इति वदामः खलु? कालवाचकः। टेम्पोरल् सीक्वेन्स्। अस्तु, तर्हि अत्र उदाहरणं किम् अस्ति? ग्रामावधिकः इत्युक्ते ग्रामस्य समीपवर्ती, उत्तरदिग्वर्ती, समीपवर्ती इति न वदामः, तस्य नेबरिङ्ग्, रिलेटिव् टु। उत्तरदिग्वर्ती, उत्तरदिग्वर्ती इत्युक्ते उत्तरदिशि विद्यमानः विद्यालयः इत्यर्थः। तर्हि ग्रामात् उत्तरः विद्यालयः। तर्हि उत्तरः इति पदं दिक्शब्दः। तस्य प्रयोगे ग्रामः इत्यस्य पञ्चमी विभक्ति। यथा ऋते इत्यनेन पदेन संस्कृतस्य पञ्चमी विभक्तिः, उत्तरः पदत्र उपयुक्तः, तेन प्रभावेन ग्रामात् इति भवति इति वयं जानीमः खलु? ग्रामात् उत्तरः, अत्र तस्य विषये सूत्रम्। अग्रे पठतु गुरुमहोदय। प्रश्नः अस्ति वा एतावत्पर्यन्तं? सर्वं भवन्तः अवगच्छन्ति वा न वा? आम् महोदय। अस्यां कक्षायां सर्वे प्रायः तूष्णीं तिष्ठन्ति इति मम अवलोकनम् अस्ति। अवगच्छामः। सर्वे बहु सुलभतया अवगच्छन्ति वा किमपि न अवगच्छन्ति? बहु सुलभतया अवगच्छामः। There are only two possibilities खलु? अस्तु, अग्रिमं वाक्यं पठतु गुरुमहोदय। अस्तु। वैशाखात् पूर्वः चैत्रः, वैशाखावधिकः पूर्वकालाभवः चैत्रः। अवयववाचिनां पूर्वादीनां योगे पञ्चमी न भवति। यथा पूर्वं कायस्य शरीरस्य पूर्वावयवः इत्यर्थः। अत्र पूर्वशब्दः अवयववाची, अतो न पञ्चमी। तस्मात् पूर्वम् अत्र किम् उक्तं? वैशाखात् पूर्वः चैत्रः। अत्र कालवाचकः पूर्वः शब्दः। वैशाखावधिकः कश्चन मासः खलु वैशाखः। चैत्रः वैशाखः इति सनातनधर्मस्य मासानां क्रमः खलु। वैशाखावधिकः पूर्वकालभवः चैत्रः। एतत् स्पष्टं? तर्हि वैशाखात् पूर्वः इति रूपम्।
अवयववाचिनां पूर्वादीनां योगे पञ्चमी न भवति। अत्र दिग्विशेषवाचकः पूर्वः शब्दः, कालवाचकः पूर्वशब्दः, तथैव पूर्व इत्यस्य अन्यः अपि अर्थः भवति। अवयववाचिनाम् इत्युक्ते यथा उदाहरणमत्र अस्ति, कायस्य पूर्वं, शरीरस्य पूर्वावयवः, पूर्व अवयवः इत्यर्थः। तथा यदि प्रयुक्तं चेत् तत्र पञ्चमी न भवति इति। I think earlier limb इति, I think that's the kind of अवयवः इत्युक्ते भागः खलु, शरीरस्य भागः कश्चन, तं दर्शनाय यदि पूर्वपदस्य प्रयोगः भवति चेत् अवयववाची पूर्वपदम् इति वक्तुं शक्नुमः। अवयववाची पूर्वपदमस्ति चेत् तादृशानां पदानां प्रयोगे पञ्चमी न भवति। उदाहरणार्थं शरीरस्य पूर्वावयवः, स्पष्टं, कायस्य पूर्वम्। अत्र पूर्वशब्दः अवयववाची, अतः न पञ्चमी। तस्मात् परम् अन्तिमं पठतु गुरुमहोदय। अञ्चुत्तरपदः ग्रामात् प्राक् अच् प्रत्ययान्तः ग्रामात् दक्षिणा आहि प्रत्ययान्तः नगरात् दक्षिणाहि। अत्र प्रत्ययाः सन्ति बहवः। तद्धितप्रत्ययाः इति प्रयोगः अस्ति। समासस्य विषये बहूनां विषयाणां कृते प्रत्ययाः सन्ति। प्रत्ययस्य विषये बहु किञ्चित् अस्माभिः ज्ञातव्यम्, अग्रे द्रक्ष्यामः। तर्हि अत्र किमस्ति, प्राक् इति पदमस्ति, अञ्चुत्तरपदः इति तस्य किञ्चित् विवरणमस्ति अत्र। तत्र न केवलं प्राक्, अन्यानि अपि पदानि सन्ति, प्रायः 3 पदानि सन्ति अञ्चुत्तरपद इत्यनेन। अत्र प्राक् इत्युक्ते पूर्वं, स एव अर्थः, ग्रामात् पूर्वं। तर्हि ग्रामात् प्राक्, प्राक् पदम् इति वयं जानीमः वा न वा? जानीमः। प्राग् इत्युक्ते पूर्वः, बहुत्र आगच्छति। आम् आमामां, किमस्ति तत्? आम्, आगच्छति तत्र। अस्तु अस्तु, तर्हि अस्तु, परीक्षात् प्राक् सम्यक् पठतु। तावदेव, परीक्षात् प्राक् सम्यक् पठतु। तर्हि प्राक् इत्युक्ते पूर्वं। तर्हि एतत् पदम् अञ्चुत्तरपदः, तत्रापि पञ्चमी विभक्तिः। दक्षिणा इत्युक्ते दक्षिणदिशि। अत्र आच् प्रत्ययः अस्ति। दक्षिणशब्दः आच् प्रत्ययः, तयोः मेलनेन दक्षिणा इति पदं भवति। दक्षिणा इति यथा मन्दिरं वयं किमपि चारिटी कुर्मः तथा नास्ति। दक्षिणा इत्युक्ते दक्षिणदिशि। अस्य विद्यालयः अस्ति, कुत्र अस्ति? ग्रामात् दक्षिणा विद्यालयः अस्ति इति समीचीनमस्ति। ग्रामात् दक्षिणा विद्यालयः अस्ति, तर्हि दक्षिणा इत्युक्ते दक्षिणदिशि। समानार्थकः अन्यत् पदमस्ति दक्षिणा हि, तत्र भिन्नः प्रत्ययः, तत्र आहि प्रत्ययः। आहि प्रत्ययान्तः समानार्थकः दक्षिणा हि, नगरात् दक्षिणा हि विद्यालयः अस्ति। एतादृशप्रयोगः प्रायः वयं सामान्यतया न पश्यामः, किन्तु पदं तु अस्ति एव। तद्धितान्तः वा महोदय? आं, प्रायः तद्धितान्तः। आम्, निश्चयेन न वक्तुं शक्नोमि, किन्तु प्रायः तद्धितप्रत्ययस्य विषये अयम्। तर्हि किं किम् अत्र? प्राक्, नो चेत् दक्षिणा दक्षिणा हि, एतादृशपदानि आच् प्रत्ययान्त आहि प्रत्ययान्तपदानि सन्ति चेदपि तत्र पञ्चमी विभक्तिः भवति। स्पष्टं? तर्हि आहत्य किं किम्? अन्य इतर इत्येषां विषये पञ्चवाक्यानि अस्माभिः दृष्टानि। आरात् इत्युक्ते दूरं समीपं वा, रते इत्युक्ते विना, दिक्शब्द इत्यनेन कालवाचकः तथैव दिक्वाचकः अपि पदम्। अञ्चुत्तरपद प्राक्, आच् इत्युक्ते दक्षिणा, आहि दक्षिणा हि, एतादृशप्रयोगाः अस्माभिः दृष्टाः। तर्हि एतैः योगे पञ्चमी विभक्तिः भवति। अत्र अपादानसंज्ञा नास्ति।
केवलं साक्षात् कैः पदैः योगे पञ्चमी विभक्तिः भवति इति उक्तमस्ति अनेन सूत्रेण। तस्मादेव उपपदपञ्चमी इति अस्ति खलु अत्र, न तु कारकपञ्चमी। अत्र अपादानसंज्ञा न भवति। स्पष्टं? केवलं कुत्रापि ऋते पदमस्ति चेत् पञ्चमी भवतु इति उक्तम्। अत्र अपादानसंज्ञा इति किमपि नास्ति। स्पष्टं? महोदय अत्र चतुर्थमे वाक्ये अत्र पूर्वादयः कालवाचकाः पूर्वादयः इति पूर्वादयः इत्युक्ते किं महोदय, कथं कालवाचकः भवति? वैशाखात् पूर्वः चैत्रः न, अत्रैव अस्ति। तस्मात् पूर्वं दिक् शब्दाः नाम रूढ्या दिक्विशेषवाचकाः पूर्वादयः, कालवाचकाः पूर्वादयः च। सत्यं, तस्यैव उदाहरणम् एतत् खलु। अत्र सम्यक्तया अत्र स्थापितं नास्ति इति मन्ये, किन्तु कालवाचकाः पूर्वादयः एतस्य उदाहरणं वैशाखात् पूर्वः चैत्रः। चैत्रः मासः, पूर्वः इत्युक्ते तस्मात् पूर्वं कालवाचकः पूर्वः, न तु दिग्वाचकः। पूर्वदिशा इति न उक्ता अत्र खलु। स्पष्टं वा? परः अपि किल महोदय, वैशाखात् परः आषाढः। परस्य विषये अत्र उक्तं नास्ति। न, पूर्वादयः इति अस्ति किल, तत्र परः अपि प्रायः विद्यते भवेत्। वा? अस्तु, सत्यं सत्यं, तस्य विषये द्रष्टव्यं किं किम् अस्ति इति। आदयः इत्यनेन अन्येषां केषां पदानां परिगणना भवति इति द्रष्टव्यम्। उत्तमः प्रश्नः। अस्तु, अग्रे शैलजा महोदय अस्ति वा? पेमाराजु आं महोदय। पठतु सप्तमम्। बाल्यात् प्रवृत्ति वा प्रवृत्ति प्रभृति पञ्चवादने उत्तिष्ठति। मासात् आरभ्य मेघो वर्षति। कार्तिक्याः प्रभृति इति भाषप्रयोगात् प्रभृत्यार्थयोगे पञ्चमी भवति। प्रभृत्यार्थयोगे इति कथनात् आरभ्य इत्यस्य योगेऽपि पञ्चमी भवति। बाल्यात् प्रभृति पञ्चवादने उत्तिष्ठति। बाल्यम् अवधिम् आदाय पञ्चवादने उत्तिष्ठति इत्यर्थः। मासादारभ्य मेघो वर्षति। मासम् अवधिम् आदाय मेघो वर्षति इत्यर्थः। आरभ्य इत्यस्य योगे द्वितीयापि भवति। अवचिमारभ्य इति भाष्यप्रयोगात् तेन सूर्योदयमारभ्य अस्तमयाजापति इति सिद्धम्। प्रारम्भं कृत्वा इत्यर्थे आरभ्य इत्यस्य योगे सप्तमी अपि। यथा आरभ्य तस्यां दशमीन्तु यावत् इति। तस्यां प्रारम्भं कृत्वा दशमीपर्यन्तं यावत् इत्यर्थः। तर्हि एतानि पदानि अस्माभिः श्रुतानि वा न वा? प्रभृति, आरभ्य इति। प्रभृति इत्युक्ते आरभ्य समानार्थकः। आरभ्य इत्युक्ते बिगिनिङ्ग् फ्रम् इति वयं जानीमः। आरभ्य। प्रभृति इत्यपि समानार्थकपदः। तर्हि अत्र किम् उक्तमस्ति? बाल्यात् प्रभृति पञ्चवादने उत्तिष्ठति। कः अर्थः? कश्चन जनः, अयं जनः प्रातःकाले पञ्चवादने उत्तिष्ठति। कदा? इदानीमेव वा? बाल्यात् आरभ्य एव, बाल्यकाले एव
सः 5 उत्तिष्ठवान् तदनन्तरम् इदानीं पर्यन्तमपि सः 5 उत्तिष्ठति। कश्चन जनः अहं नास्ति अहं नास्ति अहं न नाहमस्मि। अस्तु अस्तु तर्हि कः अर्थः? बाल्यात् प्रभृति इत्युक्ते बाल्यकालं बाल्यम् अत्र दत्तमस्ति। बाल्यम् अवधिम् आदाय। बाल्यम् इत्युक्ते बाल्यावस्था बाल्यम् अवधिम् आदाय। अवधिम् इत्युक्ते फ्रॉम दैट टाइम आदाय। महोदय एकः प्रश्नः बाल्यात् प्रभृति 5 उत्तिष्ठति इत्युक्ते इदानीमपि तादृशं करोति इति सूचितं वा? शत्रुषा न जीव अस्ति वा न वा? इदानीं तत् प्रभृति सूचितं इत्युक्ते भवति चेत् हेबिट्। पूर्वं सः बाल्यात् प्रभृति 5 अहम् उत्तिष्ठवती इदानीं न, तर्हि कथं भवति? तर्हि एतादृशं बहुकालं प्रयोगः न भवति। बाल्यात् प्रभृति 5 उत्तिष्ठामि, इदानीं किञ्चित् विलम्बेन उत्तिष्ठामि, 5:30 तादृशं करोमि चेत् कथं वक्तव्यं? तथा एव वदतु खलु। बाल्यात् प्रभृति किञ्चित् स्थगनं भवति किल, इदानीं 5 नास्ति चेत्? न 5 उत्तिष्ठति इति किञ्चित् चिन्तयतु। एतादृशी क्रिया कदा आरभ्य कदा पर्यन्तम् इति यथा भवती चिन्तयति तथा वदतु। तर्हि इदानीमपि तादृशमेव करणीयं, तदा एव प्रभृत्ये इति वक्तुं शक्नुमः। अस्मिन् वाक्ये सः अर्थः, किन्तु तथा नास्ति खलु। बाल्यात् प्रभृति विद्यालयप्रवेशनपर्यन्तं वक्तुं शक्नुमः। महाविद्यालयप्रवेशनपर्यन्तं बाल्यात् प्रभृति 5 उत्तिष्ठति। तदनन्तरं किम्? अन्यत् किमपि वदतु। धन्यवादः। अस्तु। अत्र केवलं प्रभृति इत्युक्ते आरभ्य। प्रभृतिपदेन बाल्यम् इत्यस्य 5मी विभक्तिः भवति। प्रभृतिपदस्य योगेन बाल्यम् इत्यस्य 5मी विभक्तिः। अयमेव विषयः अत्र। तदेव द्वितीयम् उदाहरणं किमस्ति? मासाद् आरभ्य मेघः वर्षति। मेघः वर्षति। तर्हि मेघः वर्षति, इदानीमेव वर्षति वा? न, मासम् अवधिम् आदाय मेघो वर्षति इत्यर्थः। तर्हि मासाद् आरभ्य मेघो वर्षति। स्पष्टम्? तर्हि आरभ्य भवतु, प्रभृति भवतु, एते पदे यत्र आगच्छतः तत्र 5मी विभक्तिः भवति। तर्हि अस्य विषये किञ्चित् सूत्रमस्ति वा? किञ्चित् वार्तिकमस्ति वा? किमपि न उक्तम् अत्र, न सूत्रं न वार्तिकं। तर्हि अत्र किमस्ति? कार्तिक्याः प्रभृति इति भाष्यप्रयोगात्। भाष्यप्रयोगात् इत्युक्ते पतञ्जलिमुनेः भाष्यमस्ति, महाभाष्यमस्ति। महाभाष्ये पतञ्जलिमुनेः व्याकरणभाष्यं पाणिनि अष्टाध्यायीम् अनुसृत्य यद् भाष्यं लिखितमस्ति तस्मिन् भाष्ये एतादृशं वाक्यं दृश्यते, कार्तिक्याः प्रभृति। यदि पतञ्जलिमुनिना एतादृशं प्रयोगं कृतं भवति तर्हि एतत् समीचीनं साधुमेव। आर्षप्रयोगः कृतं चेदपि केन? आमां भवेत्, सत्यं। तर्हि कार्तिक्याः प्रभृति इति भाष्यप्रयोगात् प्रभृत्यर्थयोगे 5मी भवति। प्रभृत्यर्थयोगे इति कथनात् किम्? आरभ्यत्यस्य योगे अपि 5मी भवति इति अर्थः। तर्हि तस्य अत्र उदाहरणद्वयं दत्तं। स्पष्टम्? तदनन्तरं किमस्ति? प्रश्नः वा? आरभ्यत्यस्य योगे द्वितीयापि भवति इति अन्यत् दत्तमस्ति। उदाहरणं भाष्ये एव अन्यत् वाक्यमस्ति कुत्रचित्, अवीचिम् आरभ्य। अस्य कः अर्थः इति अहं न जानामि। प्रायः अवीचिः इति कश्चन नरकविशेषः इति मम बोधः अस्ति। अवीचिः इति कश्चन नरकविशेषः,
नरकाणामपि प्रकाराः सन्ति खलु। तर्हि प्रायः सः एव अर्थः भवति अत्र, नो चेत् किञ्चित् अन्यमपि भवेत्, अहं निश्चयेन वक्तुं न शक्नोमि। किन्तु अत्र आरभ्य इति पदं दृश्यते, तस्मात् पूर्वं यत् पदमस्ति तस्य द्वितीया विभक्तिः अपि दृश्यते। तस्मात् किम् आरभ्यत्यस्य योगे द्वितीया अपि भवति इति वक्तुं शक्नुमः। तस्य विषये एव अत्र अन्यत् उदाहरणमपि अस्ति। सूर्योदयम् आरभ्य आस्तमयात् जपति इति किञ्चित् दत्तमस्ति। कस्मात् एतद् वाक्यम् अत्र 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 गृहीतम् इति न जानामि, तस्य अर्थः अपि किम् इति न जानामि। प्रायः अमरकोशे अस्ति महोदय, नरकभेदः, वर्गः नरकवर्गः, अवीचि पर्यायवाचि पदनं तपन, अवीचि, महारौरव, रौरव, सङ्घात, कालसूत्र इति भवेत्। वेव्लेस् इति अस्ति। किन्तु तत्र ची इति ह्रस्वः अस्ति खलु, अवीचिः इति भवेत्। आम् आम् आम्, छि इति अत्र ह्रस्वः अस्ति। दीर्घत्वं, तस्मात् एव मम अपि भ्रमः अस्ति, अवीचीम् इति अन्यत् किमपि अस्ति वा न वा इति। अस्तु, तस्य विषये अन्वेषणं कर्तुं शक्नुमः। तर्हि अस्माकं विषयः कः? आरभ्यत्यस्य योगे द्वितीया भवति, क्षम्यतां पञ्चमी भवति इति उक्तं। तदनन्तरं द्वितीया अपि भवति। तस्य प्रमाणं किं, प्रूफ् किम् इत्युक्ते भाष्यप्रयोगात् इति उक्तं। तदनन्तरं प्रारम्भं कृत्वा इत्यर्थे आरभ्यत्यस्य योगे सप्तमी अपि भवति। हैविंग स्टार्टेड इति डिफरेंट, हैविंग स्टार्टेड इज डिफरेंट खलु, फ्रॉम इज डिफरेंट, हैविंग स्टार्टेड इज डिफरेंट, भेदः अस्ति खलु। तर्हि हैविंग स्टार्टेड प्रारम्भं कृत्वा इत्यर्थे आरभ्यत्यस्य योगे सप्तमी अपि भवति। पञ्चमी भवति, द्वितीया अपि भवति, सप्तमी अपि कुत्रचित् भवति। कुत्र? यदि प्रारम्भं कृत्वा इत्यर्थे आरभ्यत्यस्य उपयोगः भवति चेत् सप्तमी भवति। उदाहरणं किम्? तस्याम् आरभ्य दशमी यावत् इत्युक्ते दशमी पर्यन्तं, तस्यां यावत् इत्युक्ते किञ्चित् अन्यत् पश्यन्तु, सप्तमी इति चिन्तयन्तु, सप्तमी दशमी, तर्हि तस्याम् आरभ्य दशमी यावत्। तर्हि अत्र आरभ्य इत्युक्ते तस्य आरभनं तदा अभवत् इत्यर्थे तत्र आरभ्यत्यस्य योजना खलु। तत्र भेदः, सूक्ष्मभेदः। अस्मिन् अर्थे आरभ्यत्यस्य सप्तमी भवति इति अर्थः। स्पष्टम्? अवीचि इति द्विवचनम् अस्ति। पुल्लिङ्गपदं प्रायः अवीचिः इति। पुल्लिङ्गे अपि अस्ति, स्त्रीलिङ्गे अपि अस्ति। स्त्रीलिङ्गे कथं भवति? स्त्रीलिङ्गे अपि अवीचि अवीचि इति, पुल्लिङ्गं स्त्रीलिङ्गं द्वयोः रूपः अस्ति, रूपम् यदि अस्ति। तथा भवति चेत् द्वितीयविभक्तौ अवीचि न भवति खलु, अवीचि एव भवतु। अवीचि, अवीचिः, अवीचि, अवीचयः इति अस्ति। अस्तु, स्त्रीलिङ्गे तर्हि अपि। द्विवचनं यदि चिन्तयामः तर्हि द्विवचने म न आगच्छति। आमाम्, तत्रापि किञ्चित् क्लेशः। अस्तु, तर्हि करोतु अन्वेषणं। युवि महोदय आगतवान्? क्षम्यतां महोदय, एक प्रश्नः अस्ति। सिम्पल्, प्रभृति किमर्थं? मीन्स् बिगिनिङ्ग् फ्रम्, बिगिनिङ्ग् फ्रम्, आरभ्य प्रभृति, द्वयोः पदयोः समानः अर्थः बिगिनिङ्ग् फ्रम्। बाल्यात् आरभ्य पञ्चवादने उत्तिष्ठति, बाल्यात् प्रभृति पञ्चवादने उत्तिष्ठति, मासात् प्रभृति मेघो वर्षति, मासाद् आरभ्य मेघो वर्षति। तर्हि एतत् पठित्वा स्थगयामः। अन्तिमः अष्टमः। तर्हि स्मिता महोदया पठितवती वा? पठामि महोदय। पठतु। गृहात् बहिः कुतः तिष्ठसि? अपपरि बहिरञ्चवः पञ्चम्याः। अपपरि बहिस् अञ्चु इत्येते पञ्चम्यन्तेन वा समस्यन्ते। यथा वनाद् बहिः, बहिर्वनम्। अनेन सूत्रेण पञ्चम्यन्तेन सह बहिः इति शब्दस्य समासविधानात् ज्ञायते यत् बहिर्योगे पञ्चमी भवति इति। बहिर्योगे पञ्चम्याः
विधायकस्य सूत्रस्य अभावेन पूर्वोक्तात् ज्ञापकात् बहिर्योगे पञ्चमी भवति। क्वचित् षष्ठी अपि श्रूयते इति व्याख्यानादिषु लिख्यते, यथा करस्य करभो बहिः इति। ज्ञापकसिद्धं न सर्वत्र इति परिभाषाम् अवलम्ब्य षष्ठी साधनीया इति तेषाम् आशयः। तर्हि अत्र सूत्रमस्ति एतद् अपपरिबहिरञ्चवः पञ्चम्याः। एतत् सूत्रं समासविधायकसूत्रमस्ति। इत्युक्ते अत्र उदाहरणमस्ति बहिर्वनम् इत्यस्य अर्थः तु वयं जानीमः सुलभतया, वनात् बहिः बहिः खलु। तर्हि एतत् सूत्रं किं करोति, यत्र बहिः अस्ति तत्र बहिर्वनम् इत्यस्य वनात् बहिः इति किं वदामः, अत्र समासवाक्यं भवितुमर्हति। अत्र विग्रहवाक्यं, क्षम्यतां, विग्रहवाक्यं बहिर्वनम् इत्यस्य किं, वनात् बहिः। तर्हि बहिर्वनम् इति दृष्ट्वा पृथक्तया यदि वदामः तर्हि वनात् बहिः भवतु इति एतत् सूत्रं वदति। पुनरेकवारं वदामि, एतत् सूत्रं कुत्र आगच्छति, यदि साक्षात् अष्टाध्याय्याम् एतत् सूत्रं द्रक्ष्यामः चेत् अव्ययभाव किं वदामः, अव्ययभावी समासः खलु, समासस्य विषये एतत् सूत्रम् आगच्छति। अस्य सूत्रस्य प्रयोजनं किम् इत्युक्ते, बहिः इति पदं यत्र आगच्छति तत्र तादृशसमस्तपदस्य विग्रहवाक्यं यदा वदामः तर्हि बहिः इत्यनेन सह यः पदमस्ति तस्य पञ्चमी भवतु इति। बहिर्वचनम् इति दृष्ट्वा तस्य विग्रहवाक्ये बहिः अस्ति इत्यस्मात् कारणात् वनम् इत्यस्य वनाद् भवतु, वनाद् बहिः इति विग्रहवाक्यं भवतु इति एतत् सूत्रं वदति। स्पष्टम्? अस्य सूत्रस्य प्रयोजनं स्पष्टं। बहिर्वनं दृष्ट्वा तस्य विग्रहवाक्यं वनाद् बहिः इति भवतु इति एतत् सूत्रं वदति। तर्हि अनेन सूत्रेण पञ्चम्यन्तेन सह बहिः इति शब्दस्य समासविधानात् ज्ञायते। पञ्चम्यन्तेन सह बहिः इति शब्दस्य समासविधानात् ज्ञायते यत् बहिर्योगे पञ्चमी भवति इति। यथा मया उक्तम्, अत्र बहिर्योगे पञ्चम्याः विधायकस्य सूत्रस्य अभावः इत्युक्ते किं, यत्र बहिः पदम् उपयुज्यते तत्र कस्य बहिः इति पृष्ट्वा तस्य पदस्य पञ्चमी भवतु इति सूत्रं नास्ति। यथा ऋते इति पदमस्ति चेत् पञ्चमी भवतु इति अस्माभिः दृष्टम्, अत्र दृष्टं खलु। संस्कृताद् ऋते संस्कृतिः दुर्ज्ञेया, एतत् उदाहरणमस्ति। अत्र किं भवति, ऋते इति पदम् आगच्छति। यत्र ऋते पदमस्ति तत्र ऋते इत्यनेन पदेन कस्य अन्वयः, संस्कृतः इत्यस्य खलु। तर्हि संस्कृतः पदस्य पञ्चमी भवतु इति अस्माभिः ज्ञातं। स्पष्टं वा? अनेन सूत्रेण एतत् सूत्रं किं वदति, पञ्चमी भवतु युक्ते, ऋते युक्ते पञ्चमी भवतु इति एतत् सूत्रं वदति। तस्य उदाहरणम् अत्र दत्तं, संस्कृतात् ऋते। स्पष्टम् एतावत्पर्यन्तं? स्पष्टं वा न वा? अत्र किं भवति, एतत् सूत्रं बहिः यत्र आगच्छति तत्र पञ्चमी भवतु इति न वदति एतत् सूत्रम्। अनेन सूत्रेण केवलम् उक्तमस्ति बहिर्वनम् एतादृशं समस्तपदमस्ति चेत् तस्य विग्रहवाक्ये वनात् बहिः भवतु इति। तर्हि बहिः शब्दः अस्ति चेत् पञ्चमी भवतु एतादृशं सूत्रं नास्ति, यथा ऋते पदस्य अस्ति। यथा ऋते पदस्य पदेन युक्ते पञ्चमी भवतु इति सूत्रमस्ति, यत् इदानीमेव अस्माभिः दृष्टं, तावत् बहिः पदेन योगेन पञ्चमी भवतु एतादृशं सूत्रं नास्ति। तर्हि अत्र किं भवति, एतत् सूत्रं दृष्ट्वा वयम् अनुमानं कर्तुं शक्नुमः, we can derive
that if such a compound word appears, then in the विग्रहवाक्यं वनादेतादृशं रूपं भवति इति सूचितं चेत् बहिः पदं यत्र अस्ति तत्रापि पञ्चमी भवतु इति अस्माभिः ज्ञानं भवति, अनुमानं भवति। तथा एव अत्र किम् उक्तमस्ति, बहिर्योगे पञ्चम्याः विधायकस्य सूत्रस्य अभावेन पूर्वोक्तात् ज्ञापकात् बहिर्योगे पञ्चमी भवति। पूर्वोक्तात् इत्युक्ते एतत् सूत्रम् उक्तमस्ति। So we're using this sutram for two purposes. The direct meaning of this sutram is that wherever there is a compound term like this, in its vigraha vakyam, you should use panchami. There is no explicit sutram that says that if bahihi is there, then do panchami. But from this sutram, we are inferring that we can also, we should also use panchami wherever there is bahi. Spashtam? That's what is mentioned here. सूत्रमपि कारक अधिकारे अस्ति वा महोदय? नास्ति नास्ति। To second chapter काrakam नास्ति एव विभक्ति विषये। कारक विधायक सूत्राणि प्रथमे एव। उपपद उपपद सत्यं सत्यं उपपद। आम् तर्हि अत्र सप्तमी अपि क्वचित् अत्र श्रूयते, क्षम्यतां षष्ठी अपि श्रूयते इति अस्ति। गृहस्य बहिः वा गृहात् बहिः वृक्षः अस्ति, तत् अपि समीचीनम्। आमामाम् सत्यं, तदेव अत्र उक्तमस्ति। बहिर्योगे तस्य विषये अपि सूत्रं नास्ति। तर्हि अत्र यथा करस्य करवः बहिः इति उदाहरणं दत्तमस्ति। क्वचित् षष्ठी अपि श्रूयते इति व्याख्यानादिषु लिख्यते। व्याख्यानेषु एतादृशं दत्तमस्ति। क्वचित् षष्ठी अपि श्रूयते बहिः इत्यस्य पदस्य उपयोगं यत्र दृश्यते तत्र। उदाहरणं करस्य बहिः करभः। करभः इत्युक्ते the back side of our palm, it seems, from wrist to the fingers. This portion is called as करभः। तर्हि करः करतलं करभः। आम्, करभः करतलः वा? करतलः करभः इति अस्ति। तर्हि करभः बहिः, कस्य? करस्य करभः बहिः करभः। ग्रामस्य बहिः विद्यालयः चिन्तयामः। तर्हि यद्यपि अत्र यस्य सूत्रस्य ज्ञापकं किं भवति? एतत् सूत्रं ज्ञापकम् इत्युक्ते if this is shedding some light, then what did we infer? Bahiryoge panchami bhavati. Then you may ask the question, gramasya bahihi vidyalaya dosha bhavati khalu iti. Tari atra tasya samadhanamasti jnapaka siddham na sarvatra iti paribhasha. This is a common axiom that wherever you are using something as a source for derivation, then you cannot consider that as a rule. If you are deriving some meaning, if there is no direct rule, and if you are deriving some meaning, then the source of that derivation cannot be considered as a rule for that derivation. Okay? So, karasya karabah bahihi ityapi prayogah samichinah jnapaka siddham na sarvatra. Etat sutram jnapaka siddham. Ayam artah jnapaka siddhah. Jnapaka siddham na sarvatra iti paribhasham avalambya shashthi sadhaniya iti tesham ashaya. So there is some more discussion here. You will see a lot of this kind of discussions, but I think this is generally probably giving an idea that where there are clear sutram, some cases sutram nasti. Astu? महोदय अपपरि अंशु इति तस्य अर्थः भवान् वक्तुं शक्नोति? अप इत्यस्य उदाहरणं द्रक्ष्यामः वा? अत्र तु दृष्टं नास्ति, अन्यत्र अस्ति वा न वा? एकनिमिषम्। अत्र मोस्ट्लि I think there are some examples here. अप खलु? अपपरि अपपरि बहि एते शब्दाः तथा च अंच धातु निर्मिताः पञ्चम्यन्तेन समर्थेन सह विकल्पेन समस्यन्ते। उदाहरणानि त्रिगर्तः भ्रष्टः देवः। त्रिगर्तेभ्यः अप
अपपरिवहे अत्र केवलम् उदाहरणं दृष्टमस्ति, तत्र अर्थः द्रष्टव्यः। त्रिगर्तं वृष्टः अपदेवः। परित्रिगर्तेभ्यः परि। परि इस् प्रायः सराउण्डिङ्ग्, अप प्रायः इस् बिलो, लोवर्। That's what I'm thinking here. बहिर्ग्रामम् इति जानीमः। अंशु अंशु इस् प्राक्। अंशु इत्यस्य विषये अस्माभिः पूर्वमपि दृष्टं खलु। अत्र दत्तं प्राक् एक्चुअली। अंश धातु निर्मिताः शब्दाः प्राक् प्रत्यक् उदक्, तत्र चकारस्य ककार भवति सन्धिं भूत्वा, यथा ग्रामात् प्राक्। तर्हि प्राच् इति युक्त्वा यदि समस्तपदं वदामः, प्रागभावः श्रुतं वा? absence बिफोर्, प्रागभावः समस्तपदम्। तत्र अभावात् प्राक् इति भवितुमर्हति समस्तपदम्। क्लियर्? अप इस् मोस्ट् लैक्लि लोवर्, परि इस् सराउण्डिङ्ग्, बहिः वयं जानीमः प्राक् इति पूर्वं। ग्रामात् प्राक्, प्राक् ग्रामात्, प्राग् इति अंच धातु निर्मितः शब्दः। अव्ययभावः समासे आगच्छति। एतत् सर्वम् अत्र दत्तमस्ति, अव्ययभावः। तर्हि अस्य सूत्रस्य कः अर्थः? अत्र आङ्ग्लभाषायामपि दत्तमस्ति। द वर्ड्स् अपपरि बहि and the words generated from the word anch, prach, pratyach, udach, etc. optionally undergo samasa with related panchamentam word, and the samasa is called avyaya bhava samasa. So this sutram is not saying that where there is bahihi use panchami, just like the other sutram. अस्तु, स्पष्टं वा? प्रगादयेषु एषः अन्तर्भवति वा न किल? तद् भिन्नम्। उपसर्गः प्रादयः, प्रादयः तद् भिन्नम्। अत्र अंच धातोः प्रत्यान्तं पदमस्ति अत्र प्राच् इति। प्र उपसर्ग अंच धातुः, अन्यतपि तत्र प्रत्ययः, अन्ये अपि प्रत्ययाः सन्ति, किञ्चित् काचित् प्रक्रिया अस्ति तत्र। स्थगयामः अत्र। I think we have a couple more upapada vibhaktayah. Tadanantaram panchami. Then the shashti is a little bit special case because tatra karakam nasti. Then saptami. Astu? स्थगयामः तर्हि। अन्तिमं प्रार्थनां करोतु तर्हि कृपया। ॐ सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते, पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ॐ शान्ति शान्ति शान्तिः। हरिः ॐ श्रीगुरुभ्यो नमः। हरिः ॐ। हरि ओम्। नमः सर्वेभ्यः। धन्यवादाः। पुनर्मिलामः। धन्यवाद। धन्यवादः। धन्यवादः।